अर्थसिद्धिकुञ्जिका स्तोत्रम्। ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हूं क्लीं यूं सः ज्वाल्य ज्वाल्य ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दने नमः कैटभहारिण्यै नमस्ते महिखार्दिते नमस्ते शुभहन्त्र्यै च निशुम्भासुरघातिने जाग्रतं हि महादेवी जपं सिद्धिं कुरुष्व मे। ऐंकारे सृष्टिरूपायै क्रींकारे प्रतिपालिका क्लींकारे कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारे वरदायिनी विचे चाभयदा नित्यं नमस्ते मन्त्ररूपिणे। ॐ धां धीं धों धुर्जटेः पत्नी वां वीं बूं वागीश्वरी क्रां क्रीं क्रूं कालिका देवी शां सिं सूं मे शुभं कुरु। हुं हुं हुंकार रूपण्यै जं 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 बनादिने भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं वीं हं छं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सिं सुं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवीं हीनां सप्तशतीं पठे न तस्य जायते सिद्धि अरण्ये रोदनं यथा। जय जय श्री रुद्रमालये गौरी तंत्रे शिव पार्वती संवादे अथ कुञ्जिका स्तोत्रं सम्पूर्णमस्तु।